ఎన్నికరా लक्ष्यं रावणे महे गातुं यज्ञपतये दैवी स्वस्ति ॐ शान्ति शान्ति शान्तिः सहस्रपादो नमों विश्वतो वृत्वाद्यरिक्तशाङ्कुलं शासनसने यथेरस्मात् विराजघायरागिराजोदिपूर्यः तजातो सजातो अतिरिच्यतः विदप्तसंदप्ताः भाइयज्ञतन्वानाः भद्रं पुरुषं वशं व्यापरिनेर्यापरापयास्ति बहुकुलदेवतानो मञ्चन्द्वगुणः स्थापयामि ॐ महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः महागणाधिपतये नमः फलिनेर्या परा पुष्पायाश्च पुष्पणे बृहत्पदे प्रदोदास्तानो मञ्चन्तकुम्भसापयामि हरिद्रादि कुङ्कुमादि परिमलपत्रकुसुमाक्षतां समर्पयामि पुष्पाणि पूजयामि कांसोऽस्मितां हिरण्यप्राकारां महद्राङ्गादने धनं मेषतां देवी सर्वकाम्यार्थसिद्धये पुत्र पौत्र धनं धान्यम् अस्मस्वाजातोदातं नैवेद्यं शिक्षा नमः गायत्र्या भास्वरा प्रथमात्रे नमः द्वितीयात्रे एकदा ब्रह्मणोपहरति एकदैवैमानः यस्यो दधाति पुष्पायाश्च पुष्पणे बृहत्पदे प्रसोदास्तानो मञ्चन्तकुम्भसाः फलं मनोरथफलं फलिनेर्या परा पुष्पायाश्च पुष्पणे बृहत्पदे प्रसोदास्तानो मञ्चन्तकुम्भसाः मन्नादमन्नाध्यायादधे कायङ्गौपस्य रक्तमेतदं मातरं पुनः विदरं च प्रयं सुवाः विराजते वाक्पदागायस्ते प्ररोचन यक्षन्महिषस्वः यत्त्वा क्रुद्धः परावपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनः स्व वीपयामसि यच्चेमन्यो परोक्तस्यामनुदध्वजे आदित्या विश्वे देवावसवच्छः समावरन् मेदिनी देवी वसुन्धरा स्यादसुधा देवी वासवी ब्रह्मवक्षसपितॄणां सोत्रं चक्षुर्मणः देवीरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्र्यानो देवी पक्ष्यञ्जी महोत्यतिष्ठतु शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी ॐ धन्यं करोषि दातारं यः लोके परत्रजा यस्मात् प्रमुच्यते धान्यामदशान्तिं प्रयच्छ मे मनसो मे अस्तु ॐ ध्रुवन्ते राजा वरुणा ध्रुवन्ते भो बृहस्पतेः ध्रुवन्त इन्द्रश्च राष्ट्रं धारयतां ध्रुवं ध्रुवम् अयं मुहूर्तोऽस्तु सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवान् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्च राष्ट्रं